ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां सुमतानुरोधेन पश्चादिपदशक्यताविच्छेदकं किं भवति इत्येवं विचारः कृतः अस्ति। तत्र व्याख्यानम्। एवं मण्डनमिश्रमतं प्राचीननैयायिकमतं वैयाकरणमतं च सन्दूष्य स्वसिद्धान्तमाह अत इति तत्तन्मतानां दुष्टत्वात् विरुद्धः। मण्डनमिश्रमतेऽपि दोषः अस्ति, प्राचीननैयायिकमतेऽपि दोषः अस्ति, वैयाकरणानां मतेऽपि दोषः अस्ति इति कृत्वा आहत्य अर्थः कः इत्येवं वक्तव्यमापन्नम्। अतः स्वसिद्धान्तः उच्यते। तत्तन्मतानां दुष्टत्वात् स्वसिद्धान्तः उच्यते। अनुभूयमानं सर्वैरप्यनुभूयमानम्। अनुभूयमानं पाकत्वयागत्वादिकमिति सर्वैः एवमेव अनुभूयते। तत्तत्फलोपधायके इति स्वाव्यवहितपूर्ववृत्तित्वसम्बन्धेन तत्तत्फलविशिष्टाः तावन्तः ये व्यापाराः तद्वृत्तीत्यर्थः। तत्तत्फलोपधायक तावद्व्यापारवृत्ति पाकत्वादिकम् अखण्डोपाधिरित्येवमस्ति। तत्र विग्रहप्रदर्शनद्वारा अर्थः उच्यते। तत् फलोपधायकं नाम किम् इति चेत् स्वाव्यवहितपूर्ववृत्तित्वसम्बन्धेन तत्तत्फलविशिष्टाः ये व्यापाराः तत्तत् फलविशिष्टत्वमेव फलोपधायकत्वं। स्वं फलं तादृशफल उत्पत्त्यव्यवहितपूर्ववृत्तित्वसम्बन्धेन फलाव्यवहितपूर्ववृत्तित्वकाले सर्वाणि कारणानि भवन्ति इत्येवम्। अतः स्वाव्यवहितपूर्ववृत्तित्वसम्बन्धेन तत्तत्फलविशिष्टः भवति फलोपधायकः। तादृशफलोपधायकाः ये तावन्तः ये व्यापाराः तद्वृत्तित्वम् इत्येवम्। तत्र तदेव अन्यया रीत्या उच्यते। यदुत्तरक्षणे फलोत्पत्तिः तद्वृत्तीत्याशयः आहत्य। यादृशफलोत्तरकाले यादृश यदुत्तरक्षणे सामग्र्युत्तरक्षणे फलोत्पत्तिर्भवति। अतः तद्वृत्ति तादृशसामग्रीवृत्ति इत्येवम् अभिप्रायः अस्ति। यादृशव्यापारवृत्तरक्षणे फलोत्पत्ति यादृशव्यापारो नाम एकः कश्चन व्यापारो न ग्राह्यः समुदायः एव तत्र विवक्षितः अस्ति। तेन धान्यक्रयणादेर्व्यावृत्तिः धान्यक्रयणादीनां च तत्र अपेक्षा नास्ति। इदानीं ओदननिष्पत्त्यर्थं तण्डुलः अपेक्षते। तण्डुलार्थं पुनः धान्यस्य क्रयणं कर्तव्यमित्येवं धान्यक्रयणादिकमपि स्वीक्रियते वा इति चेत् न, तस्य अपेक्षा अत्र नास्ति इति। सखण्डत्वे दोषतादवस्थ्यादाः अखण्डोपाधिरिति। तत्र पूर्वमेव उक्तम् अनुभूयमानं पाकत्वादिकमित्येवं। तत्र किञ्चित् सखण्डतया न अनुभूयते इति कृत्वा तत् अखण्डोपाधिरूपमित्येव स्वीक्रियते। पाकत्वादिकमेव इत्येवकारेण भूत्कारत्वादेर्व्यावृत्तिः। पूर्वं यत् वैयाकरणैः उक्तं भूत्कारत्वेन भूत्कारः बुध्यते इति तन्न तत्र पाकत्वमित्येतावदेव अस्ति। अन्यः धर्मः न बुध्यते इति। तत्सत्त्वे तादृशपाकत्वादिसत्त्वे तत्सत्त्वे किं प्रमाणम् इति चेत् पाकः इत्यनुगतप्रतीतिः प्रमाणमित्येवम् उक्तं। तादृशपाकत्वादिसामान्यसद्भावे इत्येवं तत्सत्त्वे नाम तादृशपाकत्वादिसत्त्वे अनुगतप्रतीतिरिति सर्वेष्वपि विक्लित्यनुकूलव्यापारेषु पाकः इत्येकाकारप्रतीतिः इत्यर्थः। एकाकारप्रतीतिः क्व इति चेत् सर्वेष्वपि विक्लित्यनुकूलव्यापारेषु। अतः सर्वत्र विक्लित्यनुकूलव्यापाराः तत्र पाकः इत्यनुगतप्रतीतिरस्ति। तद्बलात् तत्र अनुगतः एकः धर्मः साधयितुं शक्यते। तत्र दृष्टान्तः यथा गौः इत्याद्याकारप्रतीत्या गोत्वादिसिद्धिः तद्वत् अयं गौः इयमपि गौः इत्येवं रीत्या यथा तत्र अनुगतप्रतीतिः अनुगतम् एकं धर्मं विना नोपपद्यते। तस्माद् अनुगतः कश्चन एकः धर्मः अपेक्षते। अतः यथा तत्र तादृश अनुगतप्रतीत्या गोत्वमिति एवं सिद्ध्यति तद्वदत्रापि सिद्धिरस्ति इति भावः। फलोपधायकतावच्छेदकतया कारणतावच्छेदकतया अनुधावने बीजं प्राक्कक्षायां दृष्टमेव अस्ति च शक्यतावच्छेदकतया इति। गुणपदशक्यतावच्छेदकतया गुणत्वजातिसिद्धिवत् पचपदशक्यतावच्छेदकतया तत्सिद्धिः इति भावः।
नीलकण्ठ्याम् एवमुच्यते गुणत्वजातिः कथं सिद्ध्यति इति चेत् गुणपदशक्यतावच्छेदकतया गुणत्वं जातिः इत्येवं सिद्ध्यति इति। तद्वत् पचपदशक्यतावच्छेदकतयापि तत् सिद्धिः इत्येवम् उपपादयितुं शक्यते अनुभवतिर्नास्ति इत्येवम्। अस्य अभिप्रायः कः इत्यपि प्राक्कक्षायाम् अस्माभिः चिन्तितमासीत्। ननु फलोपधायकव्यापारत्वादेः शाब्दे भाने गौरवम् अत आह गौरवम् अत आह अत आह फलोपधायके इति। फलोपधायकव्यापारत्वादेः प्रमाणान्तरतो बोधः इत्येवमस्ति तस्य अवतरणिका। फलोपधायकव्यापारत्वादेः यदि शाब्दे भानं तर्हि गौरवं स्यात्। अतः फलोपधायकादीनां शाब्दबोधे भानं नास्ति। प्रमाणान्तरतः बोधो नाम प्रत्यक्षादितः एव बोधः भवति इति, न तु शाब्दबोधः। अतः गौरवं नास्ति इति, नातो गौरवमिति भावः। अत एव तस्य प्रमाणान्तरतः लाभादेव। अत एव फलस्यापि न द्वितीयया बोधः। यस्मात् तत्र फलोपधायकव्यापारत्वादीनां प्रमाणान्तरेण बोधः अस्ति इति कृत्वा तत्र शक्यतावच्छेदकोक्षप्रवेशः न स्वीक्रियते, तद्वत् फलस्यापि द्वितीयशक्यतावच्छेदकोक्षप्रवेशो न स्वीक्रियते। आहत्य फलं धातुनापि न बुध्यते, द्वितीययापि न बुध्यते इत्येवम्। फलोपधायक इति तदपि शाब्दबोधे भानं धातुना न भवति, द्वितीययापि फलं न बुध्यते इति। तस्य प्रमाणान्तरं फलस्यापि तन्निविष्टफलांशस्यापि इत्येवं। द्वितीयया ओदनं पचति इत्यादौ द्वितीयया तत्रापि न बुध्यते इति। अन्यथा फलाश्रयत्वस्य कर्मत्वात् तदर्थे विहितद्वितीयया फलांशस्यापि बोधापत्तिः। कर्मत्वं नाम किं? फलाश्रयत्वमिति वक्तव्यं। तदर्थे द्वितीयायाः विधानमस्ति, तर्हि पुनः फलांशस्यापि बोधः तत्र स्यात्। आश्रयत्वमिति वक्तव्यम्। इदानीं फलमित्युच्यते फलांशेऽपि बोधः अङ्गीकर्तव्यः, आश्रयत्वादि इति गौरवमादिकं स्यात्, अतः तत्र अपेक्षा नास्ति इति। तर्हि द्वितीयार्थः कः इत्यत आह अखण्डोपाधिरूपेति इति द्वितीयप्रकरणे व्यवस्थाप्यते। तदर्थतायाः नाम द्वितीयार्थतायाः अखण्डोपाधिरूपत्वं व्यवस्थाप्यते इत्यर्थः। स्थापयिष्यमाणत्वात् द्वितीयाप्रकरणे, द्वितीयाविभक्तिप्रकरणे क्व इति चेत् भेदः न द्वितीयार्थः किन्तु अधेयत्वादिकमेव इति मदनिराकरण अवसरे तत्र नैयायिकानां पक्षाः निरस्यन्ते। तत्र भेदः आधेयत्वमेव द्वितीयार्थः इति नैयायिकानां यदा पक्षः निरस्यते तत्काले एवम् अखण्डोपाधिरूपं द्वितीयकर्मत्वं व्यवस्थाप्यते इति। अनन्तरं शक्ततावच्छेदकं च तत्तद्धातुत्वम् इत्यस्ति तद्विचारः। तत्तद्धातुत्वं क्वचित्त्वत् यजित्वादिकमेव तत्र शक्ततावच्छेदकं भवति। धातुत्वं तत्तद्धातुत्वमिति व्याप्यधर्मः उक्तः। धातुत्वमिति व्यापकधर्मो न ग्राह्यः इति तु न अतिप्रसक्तत्वात्। धातुत्वं सर्वेष्वपि धातुषु अस्ति, अतः धातुत्वं शक्ततावच्छेदकमिति वक्तुं न शक्यते। धातुत्वाद्यजानतोऽपि बोधाच्च यस्य कृते धातुः इत्यादि बोधो नास्ति तेनापि तत्र तादृशधातु श्रवणेन नाम क्रियादिश्रवणेन बोधो जायते। पचति इत्यादि श्रवणेन बोधो जायते, परन्तु अत्र पचति इत्यत्र धातुः कश्चन अस्ति, प्रत्ययः कश्चन अस्ति इत्यादि न गृह्यते, तेन न ज्ञायते। तादृशकालेपि बोधः यस्मात् जायते तस्मात् तत्र शक्ततावच्छेदकं तत्तद्धातुत्वमित्याद्यपेक्षा नास्ति। न क्षन्तव्यः, धातुत्वमिति व्यापकधर्मः अपेक्षितः नास्ति। तत्तद्धातुत्वं तत्तद्धातुत्वं नाम क्वचित्त्वयजित्वादिरूपमेव, इदं तु श्रवणेनैव गृह्यते, अतः श्रमः नास्ति इति। इत्येवं स्वमतानुरोधेन अत्र क्वचि धात्वर्थस्य निरूपणं कृतमस्ति। तदुत्तरकाले पुनः मूले यत्नस्य पाकपदार्थ अनन्तर्भूतत्वव्यवस्थापनम्। अपरः अप्यंशः तत्र वैयाकरणैः उक्तः आसीत्। धातुना शरीरनिष्ठव्यापारः आत्मनिष्ठव्यापारः इत्येवं सर्वे व्यापाराः धातुनैव बुध्यन्ते इत्येवम्।
आख्यातस्य केवलं तत्र कर्ता, कर्म, भावः, संख्या, कालः इत्येवम् अर्थाः भवन्ति। यत्नः आख्यातार्थः न इत्येवम् अंशः उक्तः आसीत्। तत्र विवेकः क्रियते। पाकत्वादिकञ्च विक्लिप्तिजनकव्यापारवृत्त्येव न तु तत्प्रयोजकयत्नादिवृत्त्यपि। इदानीं तादृश अनुगतप्रतीत्या वा फलोपधायकतावच्छेदकतया वा शक्यतावच्छेदकतया वा सिद्धं यत् पाकत्वं तत् क्व स्वीक्रियते इति चेत् पूर्वमेव निरूपितं तत्तत् फलोपधायक तावद् व्यापारवृत्ति भवति इत्येवं तावत्सु व्यापारेषु स्वीक्रियते इत्येवं पूर्वं निरूपितं। तेषु व्यापारेषु यत्नः अन्तर्भूतो न वा इत्येवं विवेकः क्रियते। न तत्र नास्ति इत्येव स्वकीयसिद्धान्तः। विक्लिप्तिजनकव्यापाराः ये वर्तन्ते तद्वृत्त्येव पाकत्वं स्वीक्रियते न तु तत्प्रयोजकयत्नादिवृत्त्यपि। तादृशविक्लिप्तिप्रयोजकः यः यत्नः कृतिः तद्वृत्तिपाकत्वम् इत्यादि न स्वीक्रियते। किमर्थम्? अत्र विक्लिप्तिजनक इत्यत्र जनकमिति अपेक्षितं नास्ति, प्रयोजकमित्येव वक्तव्यं। यतोहि तत्र तण्डुलक्षालनं वा अथवा अवस्रावणं वा इत्येवं रीत्या चुल्लिपिरिधारणमित्येवं तत्र केचन प्रयोजकाः व्यापाराः अपि प्रविष्टाः वर्तन्ते। सर्वेषां तत्रत्यानां व्यापाराणां कारणत्वमित्येव नास्ति। केचन प्रयोजकभूताः व्यापाराः प्रविष्टाः। अतः किं वक्तव्यं? विक्लिप्ति अनुकूलव्यापारवृत्ति इति वक्तव्यं। तत्काले यत्नवृत्त्यपि वक्तुं शक्यते, यत्नोऽपि तत्र असाधारणतया प्रयोजकः अस्ति एव। अतः तत्र वैयाकरणैः उक्तमेव सम्यक् किल, किमर्थं युष्माभिः यत्नवृत्तित्वं न स्वीक्रियते पाकत्वस्य इति चेत् तत्र हेतुः उच्यते। पाकं करोति, करोमि इति तत्र पाठभेदः अस्ति। पाकं करोति इत्यादिना यत्नादेः पाकात् पृथग् विव्रियमाणत्वात् यस्मात् पाकापेक्षया पृथग् विवरणं दृश्यते यत्नस्य, तस्मादेव तस्य धातुवाच्यत्वं न स्वीक्रियते, पाकत्वाश्रयत्वं न स्वीक्रियते इत्यर्थः इति भावः। विवरणानुरोधेनापि अर्थः अस्माभिः शक्यार्थः निश्चेतुं शक्यते। अन्यथा विवरणस्य शक्तिग्राहकत्वमेव भज्येत। अतः तत्र इदानीं पचति इत्यस्य पाकं करोति इति विवरणं। पचति इत्यत्र अंशद्वयमस्ति, पच धातुः आख्यातं। तत्र पाकम् इति पच धातोः विवरणम्, अनन्तरम् आख्यातस्य करोति इति विवरणं। तर्हि क्रियर्थककरोतिना यस्माद् विवरणम् अस्ति तस्मात् यस्मात् पृथक् विवरणमस्ति पाकापेक्षया, पाकं करोति इति पृथक् यस्माद् विवरणमस्ति तस्मात् पाकापेक्षया विजातीय यत्नः कश्चन अन्यः अपरः अस्ति, पाके सः नान्तर्भूतः इति तु स्पष्टतया अवगम्यते। तस्मात् अत्र पाकत्वं यत्नेन अङ्गीक्रियते इति इत्यादिना यत्नादेः पाकात् पृथग् विव्रियमाणत्वात् अतः यत्ने पाकत्वं नास्ति। अनन्तरं न च घयादिसमभिव्याहृतधातोः फले एव शक्तिकल्पनात् पृथग्विवरणोपपत्तिः। यस्मात् पृथग्विवरणमस्ति तस्मात् यत्ने पाकत्वं न कल्प्यते इत्युक्तं। पृथग्विवरणम् अन्यथापि उपपादयितुं शक्यते। कथम्? इदानीं घयादिसमभिव्याहारः यदा भवति तत्काले धातोः फले एव अस्माभिः किं स्वीक्रियते? शक्तिः स्वीक्रियते इति नियमः कश्चन कल्प्यते। कथं? घयादिसमभिव्याहृतधातोः पाकम् इत्यत्र घयन्तधातुरस्ति, घयादिसमभिव्याहारः अस्ति। अतः तादृशघयादिसमभिव्याहारे सति धातोः फले एव शक्तिः कल्प्यते। किमर्थम्? अत्र धातोः भावरूपः व्यापाररूप अर्थः अनेनैव घञ् इत्यनेनैव बुध्यते। तत्र एकः कश्चन न्यायः, विशिष्टवाचकपदानां सति पृथक् व्याहारे विशेष्यमात्रपरत्वम् इत्येवं, विशेषणवाचकपदसमभिव्याहारे विशेष्यमात्रपरत्वम् इत्येवं कश्चन नियमः अस्ति। तादृशनियमः यथावदत्र न घटते, परन्तु अभिप्रायः कः? कश्चन पदार्थः विशिष्टं वक्तुं प्रभवति, अपरः पदार्थः अपि तथा विशेष्यादिकं बोधयितुमस्ति।
तर्हि तस्य विशेषणमात्रपरत्वम् इत्येवं किञ्चित् स्वीक्रियते। प्रकृते इदानीं क्वच धातोः फलावच्छिन्नव्यापारः इत्येवं परेषां मते अर्थः अस्ति। फलं व्यापारः इति द्वयमस्ति। अनन्तरं घञ् इत्यस्य शुद्धः भावः अर्थः अस्ति। तर्हि तत्र विशेष्यम् अनेन एकः शब्दः धातुः विशिष्टबोधकः। विशिष्टो नाम शक्तिद्वयमस्ति, तेन तत्र परस्परसंसर्गः अपि पूर्वमुक्तः इति कृत्वा अहं विशिष्टबोधकः इति उक्तवान्। विशिष्टं तत्र बुध्यते, नाम अर्थद्वयं तत्र बुध्यते। तत्र बुध्यमानेषु अर्थेषु यः एकः व्यापारः विशेष्यभूतः, सः घञ् इत्यनेन बुध्यते। यतोहि व्यापारः केवलशुद्धो भाव इत्यभिधीयते इत्यनेन भावशब्दस्य अर्थः निश्चितः। घञ् च भावे विहितः अस्ति इति कृत्वा भावरूपस्य तत्र व्यापारस्य घञ्पदेन बोधः अस्ति। नाम धातुना बुध्यमानेषु अर्थेषु बुध्यमानयोः अर्थयोर्मध्ये एकः अर्थः तत्र घञ्प्रत्ययेन एव बुध्यते। तस्मात् धातोः विशेषणमात्रपरत्वं भवतु इत्येवम्। यथा अत्र दिनकर्यादिषु विघ्नविघाताय कृतं मङ्गलम् इत्यस्मिन् स्थले विपद न निरर्थकम् इति यदा कथ्यते तत्काले एवमेव तत्र स्वीक्रियते। तत्र उत्पत्तिमत् अभावः घातशब्दस्य अर्थः। परन्तु अत्र विपदं पृथक् विशेषणवाचकपदसमभिधानमस्ति, विपदं पृथक् अस्ति। तर्हि तत्र विशेष्यमात्रपरत्वं घातशब्दस्य स्वीक्रियते इत्येवम्। अत्र ईषद् वैलक्षण्यमस्ति। अत्र पच धातुः विशिष्टं बोधयितुं प्रभवति। अत्र घञ् तु विशेष्यमात्रं बोधयितुं प्रभवति। तर्हि विशेष्यः व्यापारः घञ् इत्यनेनापि बुध्यते, धातुनापि बुध्यते। तस्मात् तत्र किं स्वीक्रियते, धातोः विशेषणमात्रबोधकत्वं, घञः विशेष्यमात्रबोधकत्वम् इत्येवं द्विरुक्तिः वारयितुं शक्यते इति कालिदासप्रयोगोऽपि अत्र नियामकः। सकीचकैः मारुतपूर्णरन्ध्रैः इत्यादि कालिदासप्रयोगोऽपि अत्र महाकवीनामपि तथा प्रयोगः अस्ति इत्येवं रूपेण अत्र शङ्का। घञादिसमभिव्याहृतधातोः तत्र पुनः द्विरुक्त्यादिवारणं कर्तव्यम्। अतः फले एव अस्माभिः शक्तिः कल्प्यते। अतः पृथग् विवरणम् उपपादयितुं शक्यते। कथम् इति चेत् अत्र फले एव यस्मात् शक्तिरस्ति तस्मात् फलमात्रं तत्र बुद्धं, व्यापारसामान्यं तु अत्र बोधनीयमस्ति इत्येवं रूपेण अत्र पृथग् विवरणं कर्तुं शक्यते इति। वस्तुतः तत्र घञ् इत्यनेन भावः बुध्यते इति मया उक्तं। तदपेक्षया तत्र एवम् अवतरणिका इदानीं न देया, अग्रे एवम् अवतरणिका दातुं शक्यते। इदानीं एतावदेव वक्तव्यं। घञादिसमभिव्याहृतस्थले धातुना फलं बुध्यते, घञा किं बुध्यते तन्न विचार्यते। अतः व्यापारसामान्यबोधार्थं करोति हि तत्र उपपादयितुं शक्यते, पृथग् विवरणम् उपपादयितुं शक्यते। यदि तत्रत्य धातुना सर्वोऽपि व्यापारः बुद्धः चेत् यत्नोऽपि बुद्धः, तर्हि पृथक् पाकापेक्षे पृथग् विवरणं नोपपद्येत इत्येवं भवतां शङ्का उपपद्यते। परन्तु तथा नास्ति। तत्र घञ्समभिव्याहृतस्थले फलमेव बुध्यते, अतः तत्र व्यापारः नैव बुद्धः, अतः घञापि न बुद्धः इति भवतु। अतः तत्र करोतेः अपेक्षा अस्ति इत्येवम् अवतरणिका देया मया, इत्येवं शङ्कायाः अभिप्रायः वक्तव्यः मया ईषत् अन्यथा निरूपितम्। अग्रे यद्वक्तव्यं तदिदानीमहम् उक्तवान्। अस्तु, इदानीम् एतावदेव। घञादिसमभिव्याहृतधातोः फले एव शक्तिर्भवतु। तर्हि पाकम् इति विवरणस्थपदेन तत्र व्यापारः नैव बुद्धः अस्ति इति कृत्वा करोति न सर्वे व्यापाराः बोध्यन्ते। अतः तत्र पृथग् विवरणम् उपपद्यते। पाकात् पृथग् विवरणं नाम इति, यतोहि पाकशब्दस्य फलमेव अर्थः व्यापारबोधार्थं करोति इति शब्दः प्रयुज्यते। अतः पृथग् विवरणम् उपपादयितुं शक्यते किल इति शङ्का। तत्र उच्यते अनेकशक्तिकल्पने व्यापारविषयकशक्तिप्रतिबन्धकल्पने वा गौरवात्। तथा सति अनेकाः शक्तयः कल्पनीयाः। आख्यातसमभिव्याहृतधातोः पचादिधातोः फलं व्यापारः इति अर्थद्वयम्,
आख्यातसमभिव्याहर घञादिसमभिव्याहृतधातोः केवलं फलमात्रमर्थः इत्येवं वैयाकरणमतानुरोधेन नाम फलं व्यापारः इति द्वयम् इति पूर्वं यदुक्तं तद् वैयाकरणमतानुरोधेन अस्मन्मते तु पाकः एव अर्थः व्यापारः एव अर्थः अस्ति इत्यनेकशक्तिकल्पना स्यात् अस्मन्मतानुरोधेन चिन्त्यते चेत् आख्यातसमभिव्याहारः अस्ति चेत् धातोः पाकत्वेन पाकः व्यापारः अर्थः घञादिसमभिव्याहारः अस्ति चेत् पच धातोः फलमर्थः इत्येवं अनेकशक्तिकल्पना प्रसक्तिरस्ति इति गौरवमस्ति इदानीं पुनः तत् एवं ते वक्तुं प्रभवन्ति अस्माभिः अनेकाः शक्तयः न कल्प्यन्ते अपि तु व्यापारविषयकशक्तेः प्रतिबन्धमात्रकल्पनं तत्र अत्रत्य पच धातोः अपि कः अर्थः फलं व्यापारः इत्युभयम् अर्थः अस्ति एव अथवा व्यापारः अस्ति अर्थः अस्ति एव परन्तु व्यापारविषये शक्तिमात्रं प्रतिबध्यते इदञ्च अस्मन्मतानुरोधेन वक्तुं न शक्यते इदं प्रतिबन्धकल्पनमिति अस्मन्मतानुरोधेन न भवति ते वैयाकरणाः एवं वक्तुं प्रभवन्ति यतोहि धातोः फलेपि शक्तिरस्ति व्यापारेपि शक्तिरस्ति अतः व्यापारांशे शक्तेः प्रतिबन्धो भवति नाम फलांशमात्रं बुध्यते इत्येवम् अभिप्रायेण तैः वक्तुं शक्यते इति इति अतः व्यापारविषये प्रतिबन्धः इति भवति व्यापारविषयकशक्तेः प्रतिबन्धः कल्पयितुं शक्यते इति यदि ते वदन्ति तादृशप्रतिबन्धकल्पनमेव गौरवाय भवति क्वचित् प्रतिबन्धः स्वीक्रियते यथा तत्र योगरूढिस्थले पङ्कजादिशब्देषु नैयायिकैः एवं प्रतिबद्धप्रतिबन्धकभावः स्वीक्रियते तत्र योगशक्त्यनुरोधेन पङ्कजनिकर्तृत्वेन रूपेण मण्डूकादीनामपि बोधः मशकादीनामपि बोधः स्यात् तद् वारणीयम् अतः ते तत्र किं वदन्ति तादृशपद्मत्वेन पद्मविषयकशक्त्युपस्थितिरस्ति चेत् तादृश शक्त्यंशः वर्तते इति कृत्वा पङ्कजनिकर्तृत्वेन रूपेण पद्मातिरिक्तस्य विशेष्यस्य प्रतिबन्धो भवति भानं न भवति इत्येवं बोधस्य प्रतिबन्धो भवति इत्येवम् इति यथा तत्र अंशस्य प्रतिबन्धः शक्यविशेषस्य यथा प्रतिबन्धः भवति तद्वत् अत्रापि घञ् समभिव्याहृतस्थले व्यापारविषयकशक्तेः प्रतिबन्धः तावन्मात्रं नाम अनेकशक्तिकल्पना इत्यादि नास्ति अत्रापि व्यापारः अर्थः धातोः अर्थः अस्ति एव परन्तु सः न घञ् समभिव्याहारः अस्ति इति कृत्वा सः न प्रतीयते इत्येवं कल्पयामः इत्यदि उच्यते तर्हि गौरवं प्रतिबद्धप्रतिबन्धकभावः अतिरिक्तः युष्माभिः कल्पनीयः अतः गौरवं तु अस्ति एव इत्येवम् इदानीं गौरवमपि वारयितुं शक्यते गौरवमपि वारयितुं शक्यते नाम किमर्थं गौरवं वारयितुं शक्यते किमर्थम् अस्माभिरेवं प्रतिबद्धप्रतिबन्धकभावः कल्प्यते इति चेत् तत्र यदि घञ् समभिव्याहृतस्थले पुनः धातुनापि व्यापारः बुध्यते घञापि व्यापारः बुध्यते द्विवारं नाम व्यापारस्य बोधः स्यात् तथा तु अनुभवे नास्ति अनुभवे सकृदेव व्यापारः अस्माभिः गृह्यते तत्र पाकः नाम एकः नाम सामान्यतः व्यापारः तत्र अवगम्यते द्विवारं भानम् इति तु नास्ति चैत्रः पचति इत्यादिषु स्थलेषु एकत्वं द्विवारं चैत्रः इत्यत्रापि एकत्वं पचति इत्यत्रापि एकत्वम् अवगम्यते तद्वत् तत्र नास्ति सकृदेव तत्र पाकः अवगम्यते व्यापारः अवगम्यते तर्हि यदि तत्र पृथक् प्रतिबद्धप्रतिबन्धकभावः न कल्पितः तर्हि द्विवारं भानं कथं वार्येत द्विवारभानस्य वारणं कर्तव्यम् अतः किं वदामः घञ् इत्यनेन भावः एव शुद्धः व्यापारः बुध्यते तत्समभिव्याहृतस्थले क्वच धातुना फलमात्रं बुध्यते इत्येवं प्रतिबद्धप्रतिबन्धकभावकल्पनं तादृशद्विवारभानवारणार्थतया उपयुज्यते इति कृत्वा
एतादृशप्रतिपद्यप्रतिबन्धकभावकल्पनमपि गौरवाय न भवति। लोके यः अनुभवः तादृश अनुभवनिर्वाहायैव अयं प्रतिपद्यप्रतिबन्धकभावः कल्प्यते इति कृत्वा अनुपपत्तिर्न काचन अस्ति किल इत्यदि उच्यते। ग्रामः गमनवान् इति प्रतीत्यापत्तिभयेन व्यापारप्रतीतेः अप्यावश्यकत्वाच्च। पूर्वं यः दोषः उक्तः सः दोषः अत्राप्यापतति। ग्रामः गमनवान् इत्येवम् अत्र ल्युट् अत्र भावे वर्तते। घञादिसमभिव्याहृत इत्यस्य अभिप्रायः कः? घञ् इत्युपलक्षणं। भावार्थकाः ये प्रत्ययाः, भावे विहिताः ये प्रत्ययाः, तत्प्रत्ययसमभिव्याहृतधातोः फलमात्रमर्थः इत्येवम् इति स्वीक्रियते। ग्रामः गमनवान् इति प्रतीतिः आपद्यते, यतोहि अत्र ल्युट् अस्ति। ल्युट् अपि भावे विहितः, भावार्थकः ल्युट् प्रत्ययः अस्ति। तर्हि द्विवार व्यापारस्य बोधवारणार्थं गमधातोः फलमात्रं बुद्ध इत्येवं किञ्चित् तत्र वक्तव्यं भविष्यति। तत्र अत्रापि एवम् अवतरणिका निरेय, एवम् अवतरणिका दीयते चेत् एवं प्रतीतिः वार्यते तेषां। व्यापारशक्ति द्विवारं भानं स्यात् इत्येतद्वारणार्थं फलमात्रं तत्र अर्थः इत्येतावन्मात्रं विचिन्त्य इदं दूषणमस्ति। अतः अस्माभिः प्रतिपद्यप्रतिबन्धकभावः कल्प्यते इति चेत् ग्रामः गमनवान्, गम्यर्थवान् इति दूषणं तु सम्यक् युज्यते। ग्रामः गम्यर्थवान्, गमनम् इत्यादि प्रतीतिः पूर्वं यः दोषः उक्तः सः दोषः पुनः आपतति। अतः व्यापारप्रतीतिः धातुना तत्र भवत्येव इति अत्यन्तम् आवश्यकमेव अस्ति इत्येवम्। तत्र एतत् सर्वं भवतु। इदानीं पूर्वं यत् निरूपणं कृतमस्ति अस्माभिः, यत् विशिष्टवाचकपदसमभि व्याहारः अस्ति, विशेष्यमात्रबोधार्थम् अपरः प्रत्ययः अस्ति, तर्हि विशेषणमात्रबोधकत्वं भवतु इति घञादिसमभिव्याहृतस्थले धातोः फलं व्यापारः इत्युभयमर्थः। तत्र व्यापारबोधार्थम् अपरः कश्चन प्रत्ययः अस्ति, विशेष्यबोधार्थं कश्चन अपरः प्रत्ययः अस्ति चेत् धातोः फलमात्रबोधः इत्येवं तत्र ते कदाचित् साधयितुं प्रभवन्ति। सर्वोऽपि दोषः अत्र वार्यते। सर्वोऽपि दोषो नाम, परन्तु पाकं करोतीति पृथग् विवरणं तु उपपद्यते। नाम आचार्यैः पूज्यपादैः यद्दूषणमुक्तं यत्ने पाकत्वं नास्ति। किमर्थं? पृथग् विवरणमस्ति, पाकापेक्षया पृथग् विवरणमस्ति इति यः अंशः, तस्मिन् अंशे इदं दूषणं न भवति। किं दूषणं न भवति इति चेत् विशिष्टवाचकं पदमस्ति, अपरञ्च विशेष्यवाचकं पदमस्ति, उभयोः समभिव्याहारः अस्ति। तत्र विशिष्टवाचकपदस्य विशेषणमात्रपरत्वम् इत्येवं यः नियमः स्वीक्रियते, पूर्वं यः दिनकर्यादिषुक्तः नियमः अन्यादृशः, ईषदत्र वैलक्षण्यमस्ति। तत्र विशेष्यमात्रपरत्वम्, अत्र तावत् विशेषणमात्रपरत्वम् इत्येवम् ईषद्वैलक्षण्यं भवति। न्यायस्तु स एव, युक्तिस्तु प्रमेयं तु तदेव इति तथा स्वीकृत्य घञादिसमभिव्याहृतस्थले धातुना किं भवतु? फलं बुध्यते, घञादिना व्यापारः बुध्यते इति तेषां मते पर्यवसानं भवति चेदपि पाकं करोति इति पृथग् विवरणमिति यद्दूषणं पूज्यपादैः उक्तं तद् घटते। कथं? तत्र पच धातुना तत्र परमतानुरोधेन ते एवं वदन्ति चेत् अस्माकं मते एवं नियमः नैव प्रवर्तते। किमर्थं? फलं व्यापारः धातुः अर्थ इति नास्त्येव, व्यापारः एव अर्थः, फलं नार्थः अस्ति। अतः तत्र सर्वम् उपलक्षणकक्षौ प्रविष्टमस्ति इदं सर्वम्। तर्हि त्यजगम्योः पर्यायतापत्तिः इति यद्दूषणं तदपि सर्वं वारितमस्ति कौस्तुभे। अतः फलं नैव बुध्यते। अतः अस्मन्मते तादृश धातोः फलमात्रमर्थः घञा व्यापारमात्रं बुध्यते इत्यादि दूषणम् अस्मन्मते न भवति। ते यदि वैयाकरणाः एवं वदन्ति, अन्ये वा एवं यदि वदन्ति नैयायिकाः, तर्हि एवम् इदं दूषणं तु पूज्यपादैः उक्तं दूषणं तु घटते एव। किमर्थम् इति चेत् तत्र धातुः इदानीं घञ्समभिव्याहृतधातुरस्ति, व्यापारस्य द्विवारं भानमस्ति। पूर्वोक्तन्यायेन विशेष्यवाचक
विशिष्टवाचकपदसमवधानेन यदि विशेष्यमात्रवाचकं पदान्तरमस्ति तर्हि विशिष्टवाचकस्य विशेषणमात्रपरत्वम् इति न्यायेन यदि पच धातोः फलमात्रमर्थः इति स्वीक्रियते घञ् इत्यस्य व्यापारः अर्थः तर्हि पाकः इत्यर्थः द्वाभ्यां पदाभ्यां लब्धः एव अस्ति तदपेक्षया पृथगेव करोति न कस्य विवरणं क्रियते इत्येवम् अतः यथा तत्र यथा उक्तं तद्वत् स्वीक्रियते चेदपि अस्माभिः तादृशन्यायः कालिदासादि प्रयोगोन्नीतः न्यायः स्वीक्रियते चेदपि इदं दूषणं तु घटते एव यतोहि तत्र घञन्तेन व्यापारः सर्वोऽप्यवधारितः तर्हि करोति न कस्य विवरणं क्रियते यस्मात् पृथक् करोति न यत्नः बुध्यते तस्मात् सः घञ् इत्यनेन बुध्यमानः यः भावः व्यापारः तत्र नान्तर्भूतः इत्येव वक्तुं शक्यते अतः अनुपपत्तिर्नास्ति इत्येवं परन्तु इमानि यानि दूषणानि वर्तन्ते इमानि सर्वाण्यपि दूषणानि तद् मनसि निधाय न वर्तन्ते किं मनसि निधाय इति चेत् तादृशनियमं विशिष्टवाचकपदसमविधाने सति समभिव्याहारे तत्र विशेष्यमात्रबोधकं पदमस्ति चेत् विशिष्टवाचकस्य विशेषणमात्रपरत्वम् इति नियमं मनसि निधाय इमाः कोटयः न वर्तन्ते तथा सति तत्र अग्रे निरूपणे श्रमः भवति मया तत्र भ्रमात् सः न्यायः अत्र आनीतः अस्ति भ्रमात् नाम इतः आरभ्य न च इत्यारभ्य व्यापारप्रतीतेरप्यावश्यकत्वाच्च इति पर्यन्तं यः ग्रन्थः तादृशग्रन्थोपपादनार्थम् अथवा अग्रे अनुधावनार्थं वा अग्रिमकोटौ अनुधावनार्थं वा सः न्यायः नैव आनेयः एतदुपरि एतावत्पर्यन्तम् आगत्य उपरि अस्माभिः कोटिक्रमः कर्तुं शक्यते तावत्पर्यन्तं सः अर्थः अत्र अनपेक्षितः भवति इति अस्तु उभयथापि तत्र श्रमः नास्ति इदं तु युज्यते एव यत् पूज्यपादैः दूषणमुक्तं तद् युज्यते एव अत एव विक्लिप्तिजनकव्यापारसमूहः एव पाकपदस्य अर्थः विकृतिजनकः यो यः व्यापारः तत्समूहः न तु तज्जनकयत्नादिरपि तादृशविक्लिप्तिसम्पादकः यः व्यापारः तादृशव्यापारजनकः यः यत्नः सः पाकपदार्थो न भवति तस्य पृथग् विव्रियमाणत्वेन पच्यर्थत्वाभावात् यस्मात् तस्य पृथग् विवरणमस्ति तस्मात् पच्यर्थत्वं स्वीकर्तुं न शक्यते एव इत्येवम् इति अत्र मूलं एतावत्सु अंशेषु मूलं वर्तते उत्तरकाले व्याख्यानं फूत्कारादिव्यापाराणां फूत्कारत्वादिविशेषधर्मरूपेण पचादिधातुवाच्यत्वम् इति शाब्दिकानां मतं दूषयित्वा यत्नोऽपि धातुवाच्यः एव इति तन्मतं दूषयति एतावत्पर्यन्तं पूर्वं फूत्कारादिव्यापाराणां फूत्कारत्वेन रूपेण विशेषधर्मपुरस्कारेण पचादिधातुतः प्रतीतिरस्तीत्यः अंशः शाब्दिकैः उक्तः सः अंशः एतावता पूर्वं दूषितः आसीत् इदानीं यत्नोऽपि धातुवाच्यः यत्नत्वेन रूपेण यत्नोऽपि धातुना बुध्यते इत्यंशः यः निरूपितः आसीत् सः अंशः अत्र दूष्यते तद्वक्तुं पाकत्वादिकं च इत्येवम् आरब्धम् पच्यादिधात्वर्थतावच्छेदकं पाकत्वादिकं तु इत्यर्थः पाकत्वादिकं च इत्यस्य धात्वर्थतावच्छेदकं पाकत्वादिकं तु इत्येवम् अभिप्रायेण विक्लिप्तिजनकेति विक्लिप्तिजनकाः फूत्कारादयः ये व्यापाराः तद्वृत्त्येव इत्यर्थः स्पष्टः एव एवञ्च तादृशजात्याश्रयाः फूत्कारादयः एव पश्चादिधातुवाच्याः इति भावः तादृशजात्याश्रयाः फूत्कारादयः एव तादृशजात्याश्रयः नाम फूत्कारत्वेन यद्यद्भवतः विशेषधर्माः ये ये प्रतिपादिताः तत्तज्जात्याश्रयाः फूत्कारादयः यावन्तः व्यापाराः वर्तन्ते ते पश्चादिधातुवाच्याः ते एव भवन्ति इत्येवम् अन्ये यत्नत्तु विशिष्टो न भवति इत्येवम् एव शब्दव्यावर्त्यं दर्शयति वृत्त्ये नाम व्यापारवृत्त्येव विक्लिप्तिजनकव्यापारवृत्त्येव इत्यस्य एव शब्देन किं व्यावर्त्यते इति चेत् नत्विति न तु तत्प्रयोजकयत्नादिवृत्त्यपि
तच्छब्देन फलं ग्राह्यं तत्प्रयोजकेति विक्लित्तिप्रयोजको यो यत्नादिः तद्वृत्त्यपि न इत्येवमर्थः। प्रयोजकत्वं जनकसाधारणं जनकजनकादिसाधारणं कारणेऽपि प्रयोजकत्वव्यवहारः न कारणेन कारणतावच्छेदक एवञ्च जनकजनकादिसाधारणं तद्वर्तते इति। अतः विक्लित्तेर्जनकाः फूत्कारादयः तज्जनकः यत्नादिः तद्वृत्त्यपि भवति इति न चिन्त्यम् इत्येवमर्थः। तद्वृत्त्यपि न यत्नादिः पच्चादिधातुवाच्यो नैव भवति इत्येवमाशयः। यथा गवादिपदं स्वशक्यतावच्छेदकगोत्वाश्रय गोव्यक्तीनामेव उपस्थापकं न तदनाश्रय घटादिव्यक्तीनाम् उपस्थापकं तद्वत् पच्यादिधातुरपि स्वशक्यतावच्छेदक आश्रय फूत्कारादीनामेव उपस्थापकः न तदनाश्रय यत्नादेरपि इति बोध्यम्। अत्र समीचीनतया दृष्टान्तः उच्यते। गो शब्दः यः वर्तते स कम् अर्थम् उपस्थापयति इति चेत् स्वशक्यतावच्छेदक आक्रान्तः यः अर्थः तमेव अर्थम् उपस्थापयितुं प्रभवति न तु अन्यमर्थम्। अतः गवादिशब्दस्थले स्वशक्यतावच्छेदकं यद् गोत्वं तदाश्रये गोव्यक्तीनामेव उपस्थापकं भवितुमर्हति न तु तदा अनाश्रयघटादिव्यक्तीनाम् उपस्थापकम्। अनाश्रय नाम स्वशक्यतावच्छेदकं गोपदनिरूपितशक्यतावच्छेदकं यद् गोत्वं तादृशगोत्व अनाश्रयीभूतः यः घटादिः तादृशघटादिव्यक्तीनाम् उपस्थापकं गोपदं यथा न भवति तद्वत् घटादिधातुरपि विक्लित्तिजनकतावच्छेदकः यः धर्मः पाकत्वरूपधर्मः स्वशक्यतावच्छेदकः तद्वन्तमेव उपस्थापयितुं प्रभवति तदनाश्रयीभूतः यः यत्नः तस्य उपस्थापनं तेन कर्तुं न शक्यते इत्येव। ननु फूत्कारादीनाम् इव विक्लित्यनुकूलत्व अविशेषात् यत्नादीनामपि पच्यादिधातुवाच्यत्वस्वीकारात् पाकत्वादीनां तद्वृत्तित्वमपि सम्भवत्येव इत्यत आह पाकं करोति इत्यादिना। फूत्कारादीनां यथा तत्र विक्लित्यनुकूलत्वेन ग्रहणमासीत् तद्वद् यत्नादीनामपि विक्लित्यनुकूलत्वमित्यनेन ग्रहणं कर्तुं शक्यते। तेन पच्यादिधातुवाच्यत्वं तु अङ्गीकर्तुं शक्यते। अतः पाकत्वादीनां तादृशयत्नादिवृत्तित्वमपि स्वीकर्तुं शक्यते एव अनुभवत्र नास्ति इति यदि एवं प्रश्नः क्रियते तर्हि उच्यते पाकं करोति इति पृथग्विवरणमस्ति पाकापेक्षया करोतेः यत्नस्य पृथग्विवरणमस्ति तस्मादेवम् उपपाद्यते इति भावः। आदिशब्देन पाके यतते पाकं भावयति इत्यादेर्ग्रहणं पाकं करोति इत्यादिना इत्यत्र पाके यतते इति वा भवतु पाकं भावयति इति वा भवतु इत्येवं विवरणमस्ति इति। पाकात् पृथक् इत्यस्य पाकात् नाम पच धातोः यः अर्थः तस्मात् पृथक् नाम पार्थक्येन विव्रियमाणत्वमस्ति। विव्रियमाणत्वं नाम आख्यातस्य विव्रियमाणत्वं कस्य विव्रियमाणत्वं नाम आख्यातस्य विव्रियमाणत्वमस्ति अयमर्थः। पचतीति तिङन्तं पाकं करोति इत्यनेन विव्रियते इति सर्ववादिसम्मतम्। इदं सर्वैः एवम् अङ्गीक्रियते पचति नाम पाकं करोति समानार्थकत्वमस्ति विवरणं नाम तादृश तत्समानार्थकपदान्तरेण तदर्थकथनमित्येवम् उच्यते सामान्यतः। तत्समानार्थकपदान्तरेण नाम पचति इत्यत्र तत्र पदद्वयमस्ति तत्समानार्थकं पदं पचधातोः यः अर्थः स एव पाकमित्यस्याप्यर्थः आख्यातस्य यः अर्थः स एव करोतेरर्थः इत्येवम् अवश्यमङ्गीकार्यं यतोहि अस्य विवरणत्वं तु लोकः स्वीकरोति। विवरणत्वं नाम तत्समानार्थकपदान्तरेण तदर्थकथनं समानार्थकं पदम् अन्यदस्ति तर्हि करोति न विवरणमस्ति चेत् तत्र यत्नः अर्थः इत्येवं स्वीकर्तुं शक्यते इति। अतः पचति इति तिङन्तं पाकं करोति इत्यनेन विव्रियते इति सर्ववादिसम्मतम्। विव्रियमाणे च अंशद्वयं पच इति प्रकृतिः तिप्प्रत्ययश्च यस्य विवरणं जायमानमस्ति तत्र अंशद्वयमस्ति पच धातुः तिप्प्रत्ययः तत्र प्रकृत्यर्थस्य विवरणं पाकम् इत्यनेन क्रियते।
प्रत्ययार्थस्य विवरणं करोति इत्यवश्यम् अवश्यम् अभ्युपेयम् इत्येवमस्ति स्थितिः। यत्नस्यापि पचिधातुवाच्यत्वे पाकमित्यनेनैव यत्नस्यापि विवरणविषयत्वलाभात् पुनः करोति इति विवरणं व्यर्थं स्यात्, पुनरुक्तं च स्यात्। यदि यत्नोऽपि क्वच धातुनैव बुद्धः इत्येतत् स्वीक्रियते तर्हि पाकम् इत्यनेन यत्नस्यापि बोधः जातः एव अस्ति, तर्हि पुनः तस्य बोधार्थं तत्र करोति न विवरणम् अनुपपन्नमेव स्यात्, अनपेक्षितं स्यात्, पुनः व्यर्थं स्यात्, पुनरुक्तिरपि भवति इत्येवम्। अतः धात्वर्थात् पार्थक्येन क्रियाविवरणम् अस्ति इति कृत्वा न यत्नः धातुवाच्यः अकामेनाप्यभ्युपगन्तव्यम्। यदि भवतां तथा अङ्गीकारे इच्छा नास्ति चेदपि अनायत्य प्रबलेन प्रमाणेन तथा अवधार्यते इति कृत्वा एवमेव तत्र स्वीकार्यमिति भावः। न चेति घयादिसमभिव्याहृतधातोः इत्यादि शङ्का न च अस्य पृथग्विव्रियमाणत्वोपपत्तिः इत्यत्र अन्वयः। पृथग्विव्रियमाणत्वम् उपपादयितुं शक्यते इति न च इत्येवम्। घयादीत्यादिपदेन ल्युडादेर्ग्रहणं घञ् ल्युट् इत्येवं ये भावार्थकत्वेन विहिताः प्रत्ययास्ते सर्वेपि अत्र गृहीतुं शक्याः। फले एव शक्तिकल्पना इत्येवमस्ति। एव शब्देन फूत्कारादीनां यत्नस्य च व्यावृत्तिः। फले एव शक्तिकल्पनात् फले एव न तु व्यापारे वा यत्ने वा। अतः तत्र पृथग् विवरणम् उपपादयितुं शक्यते इत्येव। क्वचादिधातुना ल्युड् घयादि समभिव्याहारे विक्लित्यादि फलमात्राभिधानात् विवरणे पाकमित्यनेन तावन्मात्रस्यैव बोधनात् तिङ्समभिव्याहृत पच्यादिधातुवाच्यतया अभिमतस्य फूत्कारयत्नादेः तेन अबोधनात् तद्बोधनाय क्रियाविवरणम् आवश्यकमेव इति भावः। इदानीं पचादिधातुना ल्युट् घयादि समभिव्याहारे विक्लित्यादिफलमात्रबोधकत्वम् एवं स्वीक्रियते। ल्युट् अस्ति वा अथवा घञ् अस्ति चेत् विक्लित्यादिफलमात्रबोधकत्वं स्वीक्रियते। किञ्च विवरणे पाकमित्यनेन तावन्मात्रस्यैव बोधनात् तर्हि अत्र विवरणवाक्ये ल्युट् समभिव्याहारः अस्ति। अतः पूर्वोक्तन्यायेन तत्र किं बुध्यते फलमात्रं धातुना बुध्यते इत्येवं तावन्मात्रस्यैव बोधनात् तिङ्समभिव्याहृतपच्यादिधातुवाच्यतया अभिमतस्य फूत्कारयत्नादेस्तेन अबोधनात् तिङ्समभिव्याहृतः यः धातुः तस्य वाच्यतया अभिमतः यः अर्थः फूत्कारादिर्वा यत्नो वा तत्र नैव बुध्यते। किमर्थं घञ्समभिव्याहारः अस्ति चेत् फलमात्रं बुध्यते। अतः तद्बोधनाय क्रियाविवरणम् आवश्यकमेव इत्येवं। तद्बोधनाय तादृशव्यापारबोधनाय व्यापारो नाम इदानीं फूत्कारयत्नादिसाधारण्येन व्यापारबोधनाय क्रियाविवरणम् उपपादयितुं शक्यते। अतः फलापेक्षया पृथग् विवरणमस्ति, व्यापारापेक्षया पृथग् विवरणमिति नास्ति इत्येवं कदाचित् ते वदेयुः इति तद्दूषयति अनेकशक्तिकल्पने इति। तिङ्समभिव्याहृतधातोः फले तदनुकूलव्यापारे यत्ने च शक्तिः ल्युट् घञादि कृत्प्रत्ययसमभिव्याहारे फलमात्रे शक्तिः इत्यस्य भवन्मते पर्यवसानात् धातोः भिन्नभिन्नशक्तिकल्पना प्रयुक्त गौरव आपत्तिः इति भावः। अनेकशक्तिकल्पना नाम एवं तिङ्समभिव्याहृतस्थले फलं व्यापारः यत्नः इत्येवं सर्वे अर्थाः भवन्ति। इदानीं ल्युट् घयादि कृत्प्रत्ययसमभिव्याहारे तु फलमात्रं बुध्यते इत्येवम् अनेकाः शक्तयः कल्पनीयाः स्युः। तत्तत् समभिव्याहार अनुरोधेन इदं सर्वं कल्पनीयम् अस्ति इति कृत्वा पुनः गौरवमस्त्येव इति। किञ्च फलमात्रे शक्तिकल्पनायाः विवरणोपपत्त्यतिरिक्तं न किञ्चित् फलमित्यपि बोध्यम्। एवं घयादिसमभिव्याहृतस्थले फलमात्रं बुध्यते इति यदस्ति तत् विवरणोपपत्त्यर्थं नाम यत्नः धातुना एव बुध्यते इति भवताम् ईप्सितमस्ति। तद् बाधकमस्ति विवरणं। तादृशविवरणं कथञ्चित् स्वमतानुरोधेन नेयम् इत्येतदर्थमेव भवता फलमात्रे शक्तिः कल्प्यते। अन्यत् किमपि तत्र प्रयोजनं नास्ति। दोषाः बहवः वर्तन्ते। अतः तत्र व्यापारः समाप्तः,
फलं तु वर्तते फलसत्तादशानां पाकः विद्यते इत्येवं पदप्रयोगः स्यात् इति यद्दूषणं पूर्वं व्याख्याकारैः उक्तः अस्ति कौस्तुभादौ उक्तः दोषः अत्र व्याख्याकारैरुद्धृतः अस्ति तादृशदोषः अत्र पुनः भवत्येव अतः तथा फलमात्रे शक्तिः इत्यादिकल्पनायाः अपेक्षा नास्त्येव गौरवं भवति इत्येवं ननु तिङ्साधारण्येन एकैव शक्तिः धातोः स्वीक्रियते परन्तु घञादेः व्यापारविषयकशक्तिप्रतिबन्धकत्वं कल्प्यते अतः विवरणोपपत्तिः अत आह व्यापारविषयके इति तिङ्साधारण्येन एकैव शक्तिः तिङ्साधारण्येन नाम तिङ् वा भवतु कृदन्त कृत् प्रत्ययाः वा भवन्तु उभयसाधारण्येन धातोः एका एव शक्तिः स्वीक्रियते अतः अनेकशक्तिकल्पना इत्यादि दोषो नास्ति परन्तु घञादेर्व्यापारविषयकशक्तिप्रतिबन्धकत्वमात्रं कल्प्यते व्यापारविषयकपदार्थोपस्थापनांशे शक्तेः प्रतिबन्धो भवति सा शक्तिः पदार्थम् उपस्थापयितुं न प्रभवति घञादिसमभिव्याहृतस्थले इत्येवं कल्पयामः अतः विवरणम् उपपादयितुं शक्यते पाकम् इत्यनेन फलमात्रं बुद्धं यतोहि घञ् अस्ति घञ् किं करोति पचुधातोः या व्यापारे शक्तिः तया शक्त्या व्यापारोपस्थापने प्रतिबन्धं जनयति इति कृत्वा तत्र फलमात्रबोधो भवति व्यापारविषयकबोधो न भवति अतः व्यापारबोधार्थं करोतिः तत्र वर्तते करोति न व्यापारस्य शरीरवृत्तिव्यापारस्य आत्मवृत्तिव्यापारस्य सर्वस्यापि करोति न तत्र बोधः अस्ति अतः पृथग् विवरणं व्यापारसामान्यमभिप्रेत्य उपपादयितुं शक्यते इत्येवम् इत्यभिप्रायः अतः व्यापारविषयिका या धातोः शक्तिः प्रतिबन्धकत्वं घञादिसमभिव्याहारस्य इति स्वीकार्यर्थः धातोः या शक्तिः विषये या धातोः शक्तिः तत्प्रतिबन्धकत्वं घञादिसमभिव्याहारस्य तादृशशक्तिप्रतिबन्धकत्वं स्वीक्रियते तथा सति इति गौरवादिति व्यापारबोधकधातुघटितसामग्रीतः व्यापारबोधप्रसक्तो तद्बोधं प्रति घञादिसमभिव्याहारस्य प्रतिबन्धकत्वकल्पने गौरवमित्यर्थः व्यापारबोधकधातुघटितसामग्री अस्ति सा समर्थः अस्ति तथापि व्यापारबोधस्य प्रसक्तिरस्ति चेदपि तद्बोधः मास्तु इति प्रतिबन्धकत्वं भवता कल्प्यते चेत् तत्र गौरवं भवति सामग्री अस्ति बोधः भवति इत्येवं रीत्या किञ्च पूर्वमिदुक्तं सः दोषः पुनः स्थिरः एव अस्ति तादृशफलसत्तादशानां व्यापारविगमेपि तत्र पाको विद्यते इत्यादि पदप्रयोगः स्यात् एवं नैव स्वीकर्तव्यमित्येवं किञ्च घञादिसमभिव्याहृतधातुतः व्यापारबोध अनुभवस्य अपलापापत्तिश्च इत्यपि बोध्यम् घञादिसमभिव्याहृतधातुतः व्यापारबोधः यः अनुभवसिद्धः तस्य अपलापः स्यात् इत्येवं फलमात्रस्य धातुवाच्यत्वे मण्डनमतोक्तदोषापत्तिः इत्याह ग्रामो गमनवान् इति ग्रामः संयोगवान् इति इतिवत् अस्यापि अबाधितार्थबोधकतापत्तौ निरुक्तार्थे साधुत्वापत्तिः ल्युड् अस्ति भावार्थतः अतः फलमात्रम् अनेन बुध्यते तर्हि ग्रामः संयोगवान् इत्यस्मिन् अर्थे ग्रामः गमनवान् इति पदप्रयोगः स्यात् इत्येवम् अबाधितार्थबोधकत्वात् अस्य वाक्यस्य प्रामाण्यं स्यात् इत्येवम् अतस्तद्वारणाय व्यापारस्यापि धातुवाच्यत्वम् अवश्यं स्वीकार्यम् इति भावः तथा सति पृथग्विवरणात् यत्नः पाकत्ववान् न भवति यत्ने पाकत्वं न भवति इति साधयितुं शक्यते न चैव तावता यत्तस्यापि धातुवाच्यत्वं सिद्धम् इति भ्रमितव्यम् ग्रामः गमनवान् इति प्रतीतिवारण अन्यथानुपपत्य यत्नातिरिक्तव्यापारस्य धातुवाच्यत्व आवश्यकत्वेपि यत्नस्यापि तदावश्यकत्वे मानाभावात् किमुक्तमस्माभिः ग्रामः गमनवान् इति प्रयोगः वारणीयः तत्र बाधः कश्चन वक्तव्यः अतः अनायते किं स्वीक्रियते ल्युट् समभिव्याहृतस्थलेपि धातुना व्यापारः बुध्यते एव अतः गमनवान् इत्यत्र व्यापारवान् इत्यर्थः प्रतीयते ग्रामे व्यापारो नास्ति व्यापारजन्यसंयोगः वर्तते इति कृत्वा बाधः अतः बाधितार्थबोधकत्वात् वाक्यम् अप्रमाणमिति एवं वक्तुं शक्यते तावतापि यत्नस्य धातुवाच्यत्वं सिद्धमिति भ्रमः न युज्यते ग्रामः गमनवान् इति प्रतीतिवारणान्यथानुपपत्य अस्माभिः तत्र व्यापारः धातुना बुध्यते इत्युच्यते चेदपि सः यत्नातिरिक्तः एव व्यापारः तत्र बुध्यते यत्नोपि तत्र व्यापारकुक्षौ प्रविष्टः इत्यस्मिन् अंशे अस्माकं तत्र तात्पर्यमेव नास्ति यतोहि पृथग् विवरणमपि उपपादनीयमस्ति ग्रामः गमनवान् इति यथा प्रयोगः वारणीयः पाकं करोति इति
इति विवरणमपि उपपादनीयम्। अतः यत्नः तत्र नान्तर्भूतः एव। धातोः यत्नवाचित्व अस्वीकारे कस्याः अप्यनुपपत्तेरभावात्। धातुः यत्नवाच्यः इति यदि न स्वीक्रियते तर्हि कश्चन दोषः भवति इत्यादि स्थितिर्नास्ति। तस्मादेवं तत्र नैव स्वीक्रियते। किञ्च प्रबलं प्रमाणमपि विवरणादिकमस्ति इति तात्पर्यं। ततः अत एव इति। ग्रामः गमनावान् इति प्रतीत्यापत्तिभयादेव इत्यर्थः। विक्लित्तिजनकव्यापारसमूहः इत्यादि। विक्लित्तिजनके इति विक्लित्तिरूपफलजनकः यः शारीरव्यापारः भूत्कारादिः तत्समूहः एव इत्यर्थः। स्पष्टः एव शब्देन फूत्कारादिशारीरव्यापारजनकस्य आत्मनिष्ठस्य यत्नस्य व्यावृत्तिः इति। तदाह नत्विति न तु तज्जनकयत्नादिरपि इत्येवम्। तज्जनकेति फलजनकव्यापारजनकः यः यत्नादिः सोऽपि तत्र धातुना बुध्यते इति न। तस्य धातुवाच्यत्वाभावेऽपि न कापि विप्रतिपत्तिरिति तात्पर्यम्। धातुतः सः न बुध्यते चेत् अन्यः कश्चन दोषः अस्ति इति तु न। धातुवाच्यत्वं ग्राह्यम्। एवञ्च यत्नस्य धात्ववाच्यत्वात् तद्विवरणाय पार्थक्येन करोति इति प्रयुज्यते इति भावः। यस्मात् धातुवाच्यत्वं नास्ति तस्मादेव तद्विवरणाय पुनः करोति न तत्र पदप्रयोगः क्रियते। विवरणवाक्ये करोति आयाति इत्येवं सर्वम् इदानीं चतुरस्रं जातम् उपपन्नं भवति इति। तदेतत् सर्वमभिप्रेत्याः तस्येति यत्नस्य पृथग्विव्रियमाणत्वेन कस्मात् धात्वर्थात् पृथक् करोति न विव्रियमाणत्वमस्ति इति कृत्वा। अतः यत्नोऽपि धात्वर्थः एव इति शाब्दिकोक्तम् अयुक्तमेव इति प्रकृतप्रघट्टकार्थः। इत्येवं तत्र अयं विचारः समाप्तः। अग्रे पुनः पुनः मूलम् एकदेशिमतखण्डनम् अत एव तेजस्संयोगमात्रं प्रत्यर्थः न तु विक्लित्त्यनुकूलव्यापारसामान्यम् इत्यपि प्रत्युक्तम्। अतः अत एव यस्मात् पूर्वोक्तः दोषः अस्ति फलमात्रं धात्वर्थ इत्युच्यते चेत् दोषः पूर्वम् उक्तः अस्ति। तस्मादेव अयमपि कश्चन पक्षः एकदेशीपक्षः निरस्तः। एतेषां कः अभिप्रायः? तत्र अनेकशक्तिकल्पने गौरवमस्ति प्रतिबद्धप्रतिबन्धकभावकल्पने गौरवमस्ति इति पूर्वं निरूपितं। तदपेक्षया सर्वत्र तेजस्संयोगः एव तत्र भवतु पचेरर्थः भवतु। तत्र फलमिति न तेजस्संयोगः इत्येव इति प्रत्यर्थः इत्येवं भवतु। यत् पाकः अस्ति नाम तेजस्संयोगः अस्ति इत्येवम् अभिप्रायः। न तु विक्लित्त्यनुकूलव्यापारसामान्यम् इति एकदेशमतं तदपि न। किमर्थम्? अग्निसंयोग अनुकूलकृत्यभाववत्यपि भक्तविक्लित्त्यनुकूल अवस्रावणकर्तरि पचति इति प्रयोगात्। तर्हि भवता पचति इत्यस्य कः अर्थः वक्तव्यः? तेजस्संयोगानुकूलव्यापारः तेजस्संयोगानुकूल कृतिमान् व्यापारवान् इत्येवं किञ्चित् वक्तव्यम्। परन्तु इदानीम् एवं चिन्तयामः कश्चित् पाकं कुर्वन् अस्ति। तत्र पूर्वमेव केनचित् स्थापितं। सः अवस्रावणमात्रं करोति। अग्निसंयोगानुकूलव्यापारः तेन नैव क्रियते। अत एव उक्तम् अग्निसंयोगानुकूलकृत्यभाववत्यपि। अग्निसंयोगानुकूलकृतिरेव तस्य नास्ति। तथापि तर्हि सः किं कुर्वन् अस्ति इति चेत् भक्तविक्लित्त्यनुकूल अवस्रावणम् ओदनः क्रियते न चरुः। ओदनः क्रियते। ओदनकरणकाले तत्र यवागूरूपजलं यद् भवति तस्य अवस्रावणं कर्तव्यम्। भक्तोदनं नाम एवं भवति। तस्य अवस्रावणं मात्रं तेन क्रियते। नाम अग्निसंयोगो न अग्नितः विभागः एव तेन क्रियते। अग्निसंयोक्तं यत् पात्रं तत् तस्मात् निष्कास्य चुल्लीतः निष्कास्य अन्यत्र संस्थाप्य पुनः तद् अवस्रावणं कर्तव्यम् इत्येवमस्ति प्रक्रिया। तन्मात्रं तेन क्रियते। इदानीम् अग्निसंयोगानुकूलकृतिरपि नास्ति व्यापारोऽपि नास्ति तथापि तत्र पचति इति पदप्रयोगः इष्यते एव। अतः भक्तविक्लित्त्यनुकूल अवस्रावणकर्तरि पचति इति प्रयोगात्। अतः अयम् अपि पक्षः न समीचीनः।
इति। तत्र पुनः व्याख्यानम् एतत् प्रसङ्गेन तेजस्संयोगमात्रं वच्यर्थ इति नैयायिकमतमपि दूषयति एकदेशमतम्। अत एवेति समनन्तरवक्ष्यमाणो हेतोरित्यर्थः। मात्रशब्दव्यावर्त्यमाह नत्विति तेजस्संयोगमात्रं वच्यर्थः। तर्हि किं न इति चेत् विक्लिप्त्यनुकूलव्यापारसामान्यं न क्वचिन न बुध्यते इत्येवं यन्मतं तदपि न। व्यापारसामान्यम् अपि तत्र व्यापारसामान्यम् इत्यपि इत्यस्ति। व्यापारसामान्यमपि फलानुकूलभूत्कारादिकमपि इत्यर्थः। अत एव इत्यस्य अर्थं विशदयति। अत एव प्रत्युक्तं नाम कः? अग्निसंयोगानुकूलकृत्यभावति इत्यादि मनसि निधाय अत एव इत्युक्तम्। इत्यस्य अर्थं विशदयति अग्निसंयोगे इति। अग्निसंयोगानुकूलाया कृतिः अग्निं काष्ठेन युनज्मि इत्याकारिका। तदभाववति चैत्रादौ काष्ठादिसम्बन्धः अनेन केनचित् कृतः अस्ति इत्येवम्। भक्तेति अन्ननिर्वर्तन अनुकूलं यत् श्रावणं यवागुश्रावणं तत् कर्तव्येपि। अन्ननिर्वर्तनार्थं तत्र यत् जलम् अवशिष्यते तद् जलस्य अवस्रावणं कर्तव्यं तद्येन क्रियते तद् यवागु जलं नाम यवागु इत्युच्यते तद् अवस्रावणकर्तव्येपि एवं प्रयोगः अस्ति प्रयोगादिति। नैयायिकमतरीत्या श्रावणस्य प्रत्यर्थत्वाभावेन तद्व्यापारस्य वर्तमानतादशायां तदाश्रयत्वेन पचति इति प्रयोगस्य इष्टस्य अनापत्तिः। नैयायिकमतरीत्या इदानीं चिन्त्यते चेत् इदं यद् अवस्रावणमस्ति सः प्रत्यर्थो नास्ति इदानीं। नाम तत्र तेजस्संयोगः एव प्रत्यर्थः। अवस्रावणं तत्र सम्बन्धः एव नास्ति तेजस्संयोगेन सह सम्बन्धः एव नास्ति। अतः तद्व्यापारस्य वर्तमानतादशानाम् अवस्रावणरूपव्यापारस्य वर्तमानतादशानां तदाश्रयत्वेन तादृश अवस्रावण व्यापार आश्रयः अवस्रावणानुकूलकृत्याश्रयत्वेन चैत्रादीनां पचति इति पदप्रयोगः इष्यते। अतः पचति इति प्रयोगस्य इष्टस्य अनापत्तिः तन्न स्यात् इत्येवं। यतोहि तत्र धात्वर्थः नैव सम्बद्धः अस्ति इत्येवं रीत्या यत्नाश्रयत्वेन तु न सः यत्नस्य नष्टत्वात्। तत्र तेजस्संयोगानुकूलयत्नः यत्नाश्रयत्वम् अस्ति किल तेजस्संयोग उपलक्षितः यः यत्नः इति तत् सर्वं नष्टमेव अस्ति अतः तदादायापि भवता वक्तुं न शक्यते इत्येवम्। पुनः मूले यत्नस्य आख्यातवाच्यत्वसमर्थनम्। अत एव पाकात् पृथग्विव्रियमाणयत्नादेः भासमानस्य भानकारणजिज्ञासायां पारिशेष्यात् आख्यातवाच्यत्वमेव। पाकात् पृथग्विवरणं यत्नस्य अस्ति यत्नस्य च भानमपि भवति। अतः भासमानस्य भानकारणजिज्ञासायां तत्र भासते चेत् किञ्चित् तत्र पदं वा आकाङ्क्षामर्यादा वा किञ्चित् अवश्यमपेक्षते। अतः किं तत्र भानं प्रति कारणं किम् इत्येवं जिज्ञासायां तत्र पदार्थविधैव भासते इति आकाङ्क्षामर्यादा इति न भवति। तर्हि पदमेव किञ्चित् वक्तव्यं। तत्र धातुपदं तु स्वीकर्तुं न शक्यते धात्वर्थात् पृथग् विवरणमस्ति। अतः अन्यत् किञ्चित् तत्र नोपलभ्यते अतः आख्यातमित्येव ग्राह्यम्। अतः परिशेषादेव आख्यातवाच्यत्वम् उपपादयितुं शक्यते। तस्मिंश्च पाकादेः प्रकारत्वं तस्मिन् नाम यत्ने पाकस्य प्रकारत्वं प्रकृत्यर्थत्वादेव। पाकः प्रकृत्यर्थः सः प्रत्ययार्थेन्वेदी इति न्यायादेव। एवञ्च प्रत्ययार्थप्राधान्यस्मृतिरपि न सङ्कोचिता भवति। वैयाकरणमते तथा सङ्कोचात्मकः बाधः अस्ति तदस्माकं नास्ति इत्येवम् अभिप्रायः निगमनं कृतम्। व्याख्यानम् एवं मतान्तरं निरस्य यत्नः आख्यातार्थः एव इति स्वमतम् उपोद्बलयति। अत एवेति मतान्तरं सर्वं निरसितं यत्नः आख्यातार्थ एव भवति सः अन्यत्र धातुकुक्षौ न प्रविशति इत्येवं। यत्नस्य धातुवाच्यत्व अयोगादेव इत्यर्थः। पाकात् पृथक् इति विक्लिप्त्यनुकूलभूत्कारादिरूपात् क्वचिद्धात्वर्थात् पार्थक्येन करोति न विव्रियमाणस्य यत्नादेः। विक्लिप्त्यनुकूलभूत्कारादिरूपः यः धात्वर्थः तदपेक्ष्य पार्थक्येन करोति न विवरणमस्ति इति यत्नादेर्विवरणमस्ति इति कृत्वा भासमानस्य इति न चात्र वानाभावः
पचति पाके यतते पाकं करोति इत्यादिविवरणस्यैव मानत्वम्। न चात्र मानः नाम भानमस्ति इत्यत्र किं प्रमाणम् इति चेत् विवरणमेव प्रमाणम् इत्येवम्। भानकारणजिज्ञासायामिति निरुक्तविवरणे यत्नस्य भासमानत्वात् विव्रियमाणादपि तद्भानमावश्यकम्। निरुक्तविवरणे नाम पाकं करोति इति विवरणे यत्नः भासते, तर्हि विव्रियमाणात् नाम पचति विव्रियमाणमस्ति पचति इति तस्मादपि तद्भानम् आवश्यकं, यत्नभानम् आवश्यकम्। अन्यथा विवरणात् शक्तिग्रह अनापत्तेः विवरणविव्रियमाणयोः समानार्थकत्वम् अपेक्षते, अन्यथा शक्तिग्रहः एव न स्यात्। विवरणविव्रियमाणयोः समानार्थकत्वनियमस्य भङ्गापत्तेश्च इत्येव। तथा च विव्रियमाणे को वा शब्दस्तद्भासकः इति जिज्ञासायां धातोः अन्यत्र व्यापृतत्वात् परिशेषात् अन्यस्य शब्दस्य अभावात् प्रत्ययः एव तत्र कारणम् इति अकामेनापि उररीकर्तव्यतया आख्यातवाच्यत्वमेव यत्नस्य सिद्ध्यति इति भावः। एवञ्च विवरणाशक्तिग्रहः इत्यपि तत्र विरुध्यते। अनन्तरं विव्रियमाणयोः समानार्थकत्वनियमः अपि भग्नः भवति इत्येव। अतः अवश्यं तत्र किं स्वीकार्यं, विव्रियमाणे को वा शब्दस्तद्भासकः इति जिज्ञासा अस्ति। तत्र धातोः अन्यत्र व्यापृतत्वम् अस्ति। धातुः केवलं शरीरवृत्तिव्यापारमेव प्रकृते बोधयति। अतः तेन तत्र यत्नः न बुध्यते इत्येव निश्चयः अस्ति। अतः अवशिष्टं परिशेषात् अन्यः कश्चन शब्दः एव नास्ति, अवशिष्टः प्रत्ययः एव। अतः तदेव अत्र कारणं, प्रत्ययः एव यत्नभानं प्रति कारणम् इति अकामेनापि स्वीकर्तव्यम् इति कृत्वा आख्यातवाच्यत्वमेव यत्नस्य आपतति इति भावः। भाने कारणस्य जिज्ञासायाम् इत्यर्थः। भानकारणजिज्ञासायां नाम भाने कारणस्य, भानं प्रति किं कारणं, भाने कारणं किम् इत्येवं जिज्ञासायाम् इत्यर्थः। तस्मिंश्च पाकादेः प्रकारत्वं। तस्मिंश्च नाम आख्यातवाच्ययत्ने पाकादेः प्रकारत्वं। पाकादेः नाम धात्वर्थस्य पाकगमनादेः इत्येवं प्रकारत्वं विशेषणत्वं। ननु वैपरीत्यमेव कुतो न इत्यतः प्रकृत्यर्थत्वादेव। प्रकृत्यर्थस्य प्रत्ययार्थं प्रति प्रकारत्वमेव इति व्याप्तेरित्यर्थः। वैपरीत्यमेव कुतः इति प्रश्नः किमर्थमिति चेत् मीमांसकरीत्या सामान्यतः जन्यं प्रधानं भवति। यागः जनकः, सः गुणभूतः, जन्यस्वर्गः सः प्रधानभूतः इति। तद्वत् यत्नः जनकः सः गुणभूतः, जन्यः अस्ति पाकः सः प्रधानभूतो भवति। अतः पाकस्य प्राधान्यम् इति वैपरीत्यं किमर्थं नेष्यते इति चेत् तत्र प्रकृत्यर्थत्वादेव इत्येवं। प्रकृत्यर्थस्य प्रत्ययार्थं प्रति प्रकारत्वमेव इति व्याप्तेः। प्रत्ययार्थः प्रधानमिति स्मृतिः आख्यातार्थ अतिरिक्ततया सङ्कोचनीया इति वैयाकरणमतमयुक्तमेव इति निगमयति एवं चेति। अयम् अंशः पूर्वं वैयाकरणमतनिरूपणकाले अन्ते उक्तः अस्ति, सङ्कोचात्मकः बाधः इति, सः अस्माकं नास्ति। आख्यातार्थयत्नस्य प्रत्ययार्थापेक्षया प्राधान्यसिद्धौ च एवञ्च नाम आख्यातार्थयत्नस्य प्रत्ययार्थापेक्षया प्राधान्यम् अस्ति एव। अतः इयं स्मृतिः सङ्कोचनीया इति निर्बन्धः नास्ति। सङ्कोचिता आख्यातार्थ अतिरिक्ततया सङ्कोचिता न भवति इत्येवम् अत्र धात्वर्थनिरूपणं समाप्तम्। इतः ऊर्ध्वम् आख्यातार्थनिरूपणम्। तदग्रिमकक्षायां पश्यामः। नमस्कारः।